भवाति नीलग्रीवा श्रीकण्ठाः सर्वादलक्षमाचराः नीलग्रीवा श्रीकण्ठादिवगुं रुद्रा उपश्रिताः ये वृक्षेषु तस्मिञ्चरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखाशक्कपर्दिनः ये अन्येषु विविद्यन्ति पात्रेषु विपतोचनानि ये पदां परिरक्षय ऐलभृदाय व्युदः ये तीर्थानि प्रचरन्ति शिखामन्तो विशङ्किनः ये एतावन्तश्च भूयापुंसश्च दिशो रुद्राविदस्थिरे तेषाकुं सहस्रयोजने वदन्मानि जन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि ये श्रामण्डं वातो वर्षविषमस्तेभ्यो दश प्राचे दश दक्षिणा दश प्रदेशे दशोदीशे दशोत्पास्तेभ्यो नमस्ते नामृडयन्तु यं विश्वो यश्च नो शिवं भोजं मे ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् पूर्वार्कमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वाभुवनाभिवेश तस्मै रुद्राय नमो अस्तु नमोऽस्तु यस्मिषत्सु धन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वामहेशौ मनसाय रुद्रं नमो यद्देवमसुरं ध्रुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वदेशयो